हरि बोला हरि बोला हरि बोला योगिनश्चैव पश्यन्तात्मानवस्थितं जग्नो प्राकृतात्मानो नैव पश्यन्ति चेतसः यदादित्यं गतं तेजो जगद्भासयतेऽखिलं यच्छं रामसि यच्चाग्नो तत्तेजो विद्धि मामगो कामाविश्वच भूतानि धारयादहमोजसा उष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधं सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविदेव चाहं द्वावैवो पुरुषो लोके